Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. Ninth chapter Rajavidya Rajaguhya Yoga, that is Yoga of royal knowledge and royal secret. One who reads his Raja Yoga will be formed. Mahatma Nastu Mam Partha Daivim Prakriti Mashitaha Bhajantya Nanya Manaso Jnatva Bhutadi Mavyayam. Mahatma Nastu Mam Partha Daivim Prakriti Mashitaha Bhajantya Nanya Manaso Jnatva Bhutadi Mavyayam. Mahatmanastu Mam Partha Daivim Prakrutimashitaha Bhajantyananya Manaso Jnatva Bhutadimavyayam. Satatam Kita Yanto Mam Yatantascha Dhudavrataha Namasyantascha Mam Bhaktya Nitya Yukta Upasate. Satatam Kita Yanto Mam Yatantascha Dhudavrataha Namasyantascha Mam Bhaktya Nitya Yukta Upasate. Satatam Kitayanto Mam Yatantascha Dhudavrataha Namasyantascha Mam Bhaktya Nitya Yukta Upasate. Jnana Yagnena Chapyanye Yajanto Mamu Pasate Ekatvena Prutaktvena Bahuda Vishvato Mukham. Jnana Yagnena Chapyanye Yajanto Mamu Pasate Ekatvena Prutaktvena Bahuda Vishvato Mukham. Jnana-yagnena chapyanye yajanto mamupasate ekatvena prutaktvena bahuda vishvato mukham. Aham kraturaham yajnah swadaha mahamausha dam mantro hama hame vajyama hamagni raham hutam. Aham kraturaham yajnah swadaha mahamausha dam mantro hama hame vajyama hamagni raham hutam. Aham kraturaham yajna swadhaha mahamaushadam mantro hamahame vajyama hamagniraham hutam. Pitaha masya jagato mata dhata pitamaha vedyam pavitra omkara ruksama yajureva cha. Pitaha masya jagato mata dhata pitamaha vedyam pavitra omkara ruksama yajureva cha. Pitaha masya jagato
माता दाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निदानं बीजमव्ययम् गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निदानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहृत् प्रभव प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यह महं वर्षं निगृह्णम्युत् सुजामि च अमृतं चैव मृत्युश्च सदसच्चाह मर्जुन तपाम्यह महं वर्षं निगृह्णम्युत् सुजामि च अमृतं चैव मृत्युश्च सदसच्चाह मर्जुन तपाम्यहमहं वर्षं निगृह्णम्युत् सुजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूत पापा यज्ञैरिष्ट्वा स्वर्गतिं पार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपाः पूत पापा यज्ञैरिष्ट्वा स्वर्गतिं पार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपा पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं पार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतागतं कामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतागतं कामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतागतं कामा लभन्ते अनन्यास् चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्यास् चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां
योगक्षेमं वहाम्यहम्। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। एप्यन्य देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम्। एप्यन्य देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम्। येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चवन्ति ते। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चवन्ति ते। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चवन्ति ते। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्ग बिन्दु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama Rama
Rama Rama Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and subscribe to show your support.